ईपीजे पाठशालायां समेषां भवतां स्वागतम्। अहं प्रभाकर प्रसादः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायकाचार्यः। अद्य मानवीयोधे गुणविवेचनम् इति पाठः प्रवर्तते। अयं मानवीयग्रन्थः भागद्वयेन विभक्तः। प्रथमः प्रमाणभागः, द्वितीयः प्रमेयभागः। तत्र प्रमाणभागे क्रमशः षण्णां प्रमाणानां विवेचनं कृतं। द्वितीये प्रमेयभागे क्रमशः द्रव्यं, सामान्यं, गुणः, कर्म, अभावः इति पञ्चपदार्थाः विवेच्यन्ते। यद्यपि तार्किकग्रन्थेषु द्रव्यं, गुणः, कर्म, सामान्यं, समवायः, विशेषः, अभावः इति क्रमः आश्रितः, अत्र तो द्रव्यं, सामान्यं, गुणः, समवायः, विशेषः, अभावः इति क्रमः आश्रियते। आदौ द्रव्यस्य प्राधान्यं, यतः परिमाणगुणाधारो द्रव्यं, गुणसामान्यादीनाम् आधारः द्रव्यं भवति, अतः द्रव्यस्य प्राधान्यात् आदौ द्रव्यस्य विवेचनं कृतं। तदनु सामान्यस्य विवेचनम् अत्र क्रियते। अस्य किं कारणम् इति चेत्, यतः गुणलक्षणे उक्तमस्ति कर्मभिन्नत्वे सति अवान्तरजातिमत्वे सति उपादानत्वरहितत्वम्। अतः जातिघटितत्वात् अस्य लक्षणस्य आदौ जातेः सामान्यज्ञानम् अपेक्षते। तदर्थं द्रव्यपदार्थविवेचनानन्तरं जातिपदार्थः विवेचितः, तदनु गुणपदार्थः विचार्यते। एतेषां पदार्थानाम् उल्लेखः मीमांसासूत्रेष्वेव उपलभ्यते। तत्र तृतीयाध्याये अथातशेषलक्षणम् इति शेषलक्षणविचारे शेषः कः इति सन्देहे शेषपरार्थत्वात् इति शेषलक्षणम् उक्तं। तदनन्तरं शेषस्य लक्ष्या के इति विचारे द्रव्यगुणसंस्कारेषु भादरिः इति सूत्रे द्रव्यस्य, गुणस्य, संस्कारस्य च उल्लेखः कृतः। तदनन्तरं तत्रैव कर्माण्यपि फलार्थत्वात् इति सूत्रेण कर्मणः विवेचनं कृतमस्ति। कर्मणः विवेचनम् अस्य शास्त्रस्य प्रधानभूतम् अस्ति, अतः तद्विषये सन्देहो नास्ति। द्रव्यस्यापि उल्लेखः ग्रन्थे लभ्यते, गुणस्यापि, कर्मणः। सामान्यस्यापि प्रथमाध्याये तृतीयपादे आकृतिस्थपरार्थत्वात् इत्यत्र सामान्यस्यापि उल्लेखः दृश्यते। एवम् अभावपदार्थः निषेधविचारावसरे प्रतिपादितः, अतः पञ्चपदार्थानाम् उल्लेखः सूत्रे एव उपलभ्यते। इदानीं द्रव्यपदार्थस्य विवेचनानन्तरं गुणपदार्थस्य विवेचनं क्रियते। लक्षणप्रमाणाभ्यां वस्तुसिद्धिः इति न्यायेन अत्रापि आदौ गुणपदस्य अर्थात् गुणपदार्थस्य किं लक्षणम् इति विवेच्यते। कर्मभिन्नत्वे सति अवान्तरजातिमत्वे सति उपादानत्वरहितत्वं गुणत्वम् उक्तं च इदं लक्षणं। कर्मणो व्यतिरिक्तत्वे सत्यवान्तरजातिमान् उपादानत्वनिर्मुक्तो गुणो गुणविदां मतः। अत्र लक्षणे उपादानत्वरहितत्वं गुणत्वम् इत्येतावन्मात्रोक्तौ सत्तायाम् अभावे चातिव्याप्तिः, अतः उक्तं विशेषणम् अवान्तरजातिमत्वे सतीति। सत्तायाम् अभावे च अवान्तरजातेरभावात् तेन नातिव्याप्तिः। अवान्तरजातिमत्वे सति उपादानत्वरहितत्वं गुणत्वम् इत्येव उक्तौ कर्मणि अतिव्याप्तिः, अतः तद्वारणाय कर्मभिन्नत्वे सति इति विशेषणं दत्तं। तेन कर्मणि नातिव्याप्तिः। कर्मणो भिन्नत्वे सति अवान्तरजातिमत्वं गुणत्वम् इत्युक्तौ द्रव्ये अतिव्याप्तिः, अतः उपादानत्वरहितत्वम् इत्युक्तम्। एवञ्च अतिव्याप्ति अव्याप्तिरहितत्वात् इदं लक्षणं निर्दुष्टम् इति वक्तुं शक्यते। इदानीं गुणभेदाः विचार्यन्ते। गुणभेदाः गुणानां संख्या। भाट्टापि तार्किकाणामिव 24 गुणाः सन्ति इति स्वीकुर्वन्ति, परन्तु अत्र केचन गुणाः तार्किकाणां नाङ्गीक्रियन्ते, केचन अन्ये गुणाः तार्किकाणाम् अभिमताः स्वीक्रियन्ते। अत्र ग्रन्थे स्वीकृता गुणाः रूपरसगन्धस्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग
परत्वापरत्व गुरुत्व दवस्थ स्नेह बुद्धि सुख दुःखेश्चाद्वेष प्रयत्न संस्कार ध्वनि प्राकट्य शक्ति भेदा चतुर्विंश विधाः। ध्वनि प्राकट्य शक्तीनां अत्र गुणत्वं स्वीक्रियते इति विशेषः। तार्किकोक्तानां शब्दस्य धर्माधर्मयोश्च गुणत्वं नाङ्गीक्रियते। शब्दस्य द्रव्यत्वं धर्माधर्मयोः कर्मत्वमिति तार्किकमताद् विशेषः। इदानीमत्र रूपादीनां क्रमेण स्वरूपम् उच्यते। रूपं चक्षुरिन्द्रियमात्रग्राह्यो गुणो रूपम्। अत्र मात्रपदाभावे चक्षुषा त्वगिन्द्रियेण च गृह्यमाणस्य संख्यागुणस्य सत्वात् तत्र अतिव्याप्तिः, अतः मात्रपदं दत्तं। रूपं चक्षुषैव गृह्यते न त्विन्द्रियान्तरेणेति लक्षणसमन्वयः। गुणपदं न निवेश्यते चेत् चक्षुरिन्द्रियमात्रग्राह्ये रूपत्वजातो अतिव्याप्तिः, अतः तद्दत्तम्। अतः चक्षुरिन्द्रियमात्रग्राह्यो गुणः इति रूपस्य लक्षणं निर्दुष्टम्। रूपमिदं पृथिव्यां जले तेजसि तमसि च वर्तमानं शुक्लकृष्ण पीतरक्तश्यामभेदेन पञ्चविधं रूपं। रसः रसनेन्द्रियमात्रग्राह्यो गुणः। रसनेन्द्रियं जिह्वा पृथिव्यां जले च वर्तते। मधुर तिक्त आम्ल कषाय कटुलवणभेदेन षड्विधः। गन्धः घ्राणेन्द्रियमात्रग्राह्यो गुणः। घ्राणेन्द्रियं नासिका पृथिव्यामेव गन्धः स्वीक्रियते। सतगन्धः सुगन्ध दुर्गन्ध साधारणभेदेन त्रिविधः इति ग्रन्थकारेण गन्धस्य त्रैविध्यं स्वीकृतं। जले वायौ च यो गन्धः प्रतीयते स पृथिवीसम्बन्धादेवेति गन्धः पृथिव्या एव विशेषगुणः। स्पर्शः त्वगिन्द्रियमात्रग्राह्यो गुणस्पर्शः पृथिव्यां जले तेजसि वायौ च वर्तमानः विशेषगुणः। शीतोष्ण-उष्णशीतभेदेन त्रिविधः। संख्या एकत्वादिव्यवहारहेतुः संख्या सर्वद्रव्यवर्तित्वा सामान्यगुणः इत्युच्यते। एकादिपरार्धपर्यन्ता संख्या व्यवह्रियते। उक्तञ्च एकं दशशतं चैव सहस्रमयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च पुनः खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमात् इति। परिमाणं मानवव्यवहारकारणीभूतो गुणः। सर्वद्रव्यवर्ती सामान्यगुणः। अणुमहद्दीर्घाधिभेदभिन्नं परिमाणम् आढकादिबहुभिः नामभिः व्यवह्रियते। पृथक्त्वं भेदव्यवहारकारणं सर्वद्रव्यगतं सामान्यगुणः। अत्र घटात् पटो भिन्नः इति भेदव्यवहारो भवति। भेदव्यवहारार्थं पृथक्तगुणः स्वीकार्यः। अतः सर्वेषु द्रव्येषु कार्यद्रव्येषु नित्यद्रव्येषु च पृथक्त्वमस्ति इति भाट्टाः स्वीकुर्वन्ति। प्राभाकरास्तु पृथक्त्वं नित्यद्रव्येष्वेव स्वीकुर्वन्ति। उक्तञ्च प्राभाकरैः पदार्थदीपिकायां पृथक्त्वं तु गुणो नित्यद्रव्येषु परमाणुषु भवेद्व्यावर्तको धर्मः कार्यद्रव्येषु नेष्यते इति। अत्र प्राभाकराणाम् अयमाशयः पदार्थानां स्वरूपमेव भेदः। प्रत्यक्षगम्येषु कार्यद्रव्येषु द्रव्यप्रत्यक्षादेव भेदज्ञानं भवति। अप्रत्यक्षेषु नित्यद्रव्येषु विभुद्रव्येषु स्वरूपज्ञानाभावात् भेदो न ज्ञायते। अतः भेदव्यवहारकारणं पृथक्त्वं नित्यद्रव्येषु स्वीक्रियते। भाट्टानां मते पदार्थानां स्वरूपमेव भेदः इति नाङ्गीक्रियते, अपि तु पदार्थानां धर्मः भेदः। अन्यथा घटस्य भेदः पटे इति व्यवहारो न स्यात्। अतः नित्यद्रव्येषु यथा पृथक्त्वं स्वीक्रियते तथैव कार्यद्रव्येष्वपि पृथक्त्वं स्वीकार्यमिति भाट्टानाम् आशयः। संयोगः संयुक्त इति व्यवहारहेतुः गुणसंयोगः। घटपटौ संयुक्तौ घटः एभिः संयुक्तः इत्यादि व्यवहाराः परस्परम् एकस्य अन्यैः सह सम्बद्धत्वबोधकाः लोकप्रसिद्धाः। एतादृशव्यवहारहेतुः गुणः संयोगः। संयोगः अन्यतरकर्मजः उभयकर्मजः संयोगश्चेति त्रिविधः। तत्र पाषाणहस्तयोः संयोगः अन्यतरकर्मजः, युध्यतो मल्लकृष्णयोः संयोगः उभयकर्मजः, हस्तवृक्षसंयोगात् कायवृक्षसंयोगः संयोगजसंयोगः। विभागः विभक्तः इति व्यवहारहेतुगुणः विभागः। अविभुद्रव्यमात्रवर्ती विशेषगुणः। उभयकर्मजः अन्यतरकर्मजः विभागज इति त्रिविधः। पाषाणात् हस्तस्य विभागः अन्यतरकर्मजः, युध्यतोः मल्लकृष्णयोर्विभागः उभयकर्मजः, हस्तवृक्षविभागात् शरीरवृक्षविभागः विभागजविभागः। परत्वापरत्वे परापरव्यवहारहेतुः गुणौ परत्वापरत्वे दिक्कृतपरत्वापरत्वे कालकृतपरत्वापरत्वे इति परत्वापरत्वयोः द्वैविध्यम्।
दूरस्थिते प्रतीयमानं परत्वं समीपस्थिते प्रतीयमानम् अपरत्वं च दिक्कृते वृद्धे प्रतीयमानं परत्वं युवके प्रतीयमानम् अपरत्वं च कालकृते द्वावपेतौ विशेषगुणौ गुरुत्वं पतनसमवायिकारणीभूतो गुणः विशेषगुणः पृथिव्यां जले च स्वीक्रियते द्रवत्वं स्यन्दने हेतुभूतो विशेषगुणः पृथिव्यां जले तेजसि च वर्तमानः गुणः द्रवत्वं द्विविधं स्वाभाविकं नैमित्तिकं चेति तत् स्वाभाविकं द्रवत्वं जले एव पृथिव्यां जलसंयोगात् सुवर्णादे अग्निसंयोगात् इति नैमित्तिकद्रव्यत्वम् अन्यत्र स्नेहः चूर्णादिपिण्डीभावहेतुः गुणः स्नेहः रोटिका निर्माणार्थं गोधूमादिचूर्णानां जलसहायेन पिण्डीभावः क्रियते तत्र पिण्डीभावस्य कारणं जलस्थितः स्नेहगुणः इति उच्यते अतः जलमात्रवर्ती विशेषगुणः बुद्धिः बुद्धिरत्र ज्ञानं न तु सांख्यादिवादिनामेव महत्तत्वं सांख्यदर्शने तावत् प्रकृतिः ततो महतो अहङ्कारः अहङ्कारात् पञ्चतन्मात्राणि ततः पंचमहाभूतानि एकादश इन्द्रियाणि इति क्रमः स्वीक्रियते अतः तन्मते महत्तत्वम् इति बुद्धिः इत्युच्यते अध्यवसायो बुद्धिः इति लक्षणं तैः स्वीक्रियते अत्र तु बुद्धिर्नाम ज्ञानमेव यथा न्यायदर्शने स्वीक्रियते अत्रापि एवमेव बुद्धिः उपलब्धिः ज्ञानमिति अनर्थान्तरं बुद्धिः प्राकट्य अन्यथानुपपत्तिगम्यः आत्मविशेषगुणः ज्ञानमिति च गीयते प्राभाकराः शाङ्करवेदान्तिनश्च ज्ञानं स्वप्रकाशमिति वदन्ति शाङ्कराः पुनः ज्ञानस्य प्रकाशार्थं ज्ञानान्तरं नापेक्षते अतः अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वरूपं स्वप्रकाशत्वं ज्ञाने स्वीकुर्वन्ति प्राभाकरास्तु सर्वदा ज्ञानम् उत्पद्यमानं विषयात्मानौ प्रकाशयदेव प्रकाशते दीपवत् इति वदन्तः सविषयकज्ञानस्वप्रकाशत्वं स्वीकुर्वन्ति अतः प्राभाकरमते विषयम् आत्मानञ्च विहाय ज्ञानं कदापि नोदेति यदा ज्ञानं प्रकाशते तदा अर्थात्मानौ सहैव प्रकाशते नैयायिकास्तु ज्ञानं मानसप्रत्यक्षमिति वदन्ति भाट्टास्तु ज्ञानं प्रत्यक्षमेव न भवति अर्थापत्तिप्रमाणेन सिद्ध्यति इति मन्यन्ते अत्र संवेदनम् अर्थात् ज्ञानं स्वप्रकाशं न भवति वस्तुत्वात् घटवद् इत्यनुमानेन ज्ञानस्य स्वप्रकाशत्वं न युक्तमिति निश्चीयते ग्रन्थकारैः ज्ञानञ्च अयथार्थस्मरण अनुवाद यथार्थरूपेण चतुर्विधं सुखम् इतरेश्चानधीन इच्छाविषयः आत्मनः विशेषगुणः सुखम् धनादौ इच्छा सुखेश्चा निबन्धना सुखे तु स्वाभाविकी इच्छा अतः अभिलाषा विषयभूतं सुखम् आत्मविशेषगुणः इति स्वीक्रियते सुखं मानसप्रत्यक्षगम्यं सुखं पुनः त्रिविधम् ऐहिकं स्वर्गसुखं मोक्षसुखं चेति तत्र सच्चन्दनवनितारिजन्यं सुखम् ऐहिकसुखम् एतच्च दुःखमिश्रितमेव स्वर्गसुखं तु देशान्तरप्राप्यं दुःखरहितं स्वर्गसुखमिदं सातिशयम् ऐहिकसुखं स्वर्गसुखमिति सुखद्वयमपि धर्मजन्यमेव मोक्षसुखं निरतिशयं दुःखं स्वाभाविकद्वेषविषयः आत्मनः विशेषगुणः तद्विविधम् ऐहिकम् आमुष्मिकं च रोगादिजन्यम् ऐहिकं दुःखं रौरव महारौरवादि नरकयातनारूपम् आमुष्मिकं दुःखम् इच्छा ममेदं स्याद् इत्येवमादिरूपा इच्छा आत्मनः विशेषगुणः मानसप्रत्यक्षगम्यः द्वेषः शत्रुविषयो भावविशेषः द्वेषः विशेषगुणः मानसप्रत्यक्षगम्यः प्रयत्नः कायिकादिकर्मजनकः आत्मनः विशेषगुणः मानसप्रत्यक्षगम्यः प्रयत्न एव कृति इत्युच्यते एवञ्च बुद्धिसुखदुःखेश्चाद्वेषप्रयत्नाः षड् आत्मविशेषगुणाः तत्र बुद्धिव्यतिरिक्तं सुखादिपञ्चकं मानसप्रत्यक्षगम्यं सुखादिगुणानां मानसप्रत्यक्षत्वं न्यायनेऽपि स्वीक्रियते अयं विशेषः तार्किकैः बुद्धेरपि मानसप्रत्यक्षगम्यत्वं प्रोच्यते भाट्टैः बुद्धेः अर्थापत्तिगम्यत्वं स्वीक्रियते क्वचित् शास्त्रदीपिकायां बुद्धेः अनुमानगम्यत्वमपि स्वीकृतं संस्कारः संस्कारो द्विविधः लौकिको वैदिकश्च लौकिकसंस्कारः पुनः त्रिविधः वेगो भावना स्थितिस्थापकश्चेति वेगः क्रियाहेतुः विशेषगुणः पृथिव्यादिपञ्चद्रव्यवर्ती भावना अनुभवजन्यः स्मृतिहेतुः आत्मनः विशेषगुणः भावना स्थितिस्थापकः अन्यथाभूतस्य तादवस्थ्यापादकः विशेषगुणः
स्पर्शवस्तु द्रव्येषु वर्तमानः गुणः स्थितिस्थापकः। उक्तञ्च वेणुरन्ध्रप्रयुक्तं वा बद्धं वा बहुवत्सरं मुच्यमानं स्वलाङ्गूलं वक्रभावं न मुञ्चति। एवं लौकिकसंस्काराणां त्रैविध्यम् उक्तम्। इदानीं वैदिकसंस्कारः यागादिकर्मसु भूतभाव्युपयोगी द्रव्यमात्रवर्ती विशेषगुणः। व्रीहीन् प्रोक्षति, व्रीहीन् अवहन्ति इत्यादि विधिभिः व्रीह्यादीन् उद्दिश्य विहितैः प्रोक्षणादिभिः व्रीह्यादिद्रव्येषु संस्कारः उत्पद्यते। उक्तञ्च वार्तिके भूतभाव्युपयोगं हि संस्कार्यं द्रव्यमिष्यते इति। ध्वनिः वायुगुणः शब्दाभिव्यञ्जकः। ध्वनिः तार्किकैः गुणत्वेन न स्वीक्रियते। तार्किकैः शब्दस्य द्वैविध्यं स्वीकृतं। वर्णात्मकः शब्दः ध्वन्यात्मकश्चेति। भाष्टैस्तु शब्दः नित्यः विबुद्धव्यमिति स्वीक्रियते। वाचकावाचकभेदेन शब्दस्यैव द्वैविध्यं स्वीक्रियते। द्विविधस्यापि शब्दस्य ध्वनिव्यङ्ग्यत्वं स्वीक्रियते। तत्र ताल्वादिव्यापारजन्यध्वनिव्यङ्ग्यः वाचकशब्दः वर्णात्मकः। अयं भावः गकारादिवर्णाः नित्याः सर्वत्र विद्यमानाः ताल्वादिव्यापारैः ध्वनिः जन्यते। ध्वनिश्च शब्दं व्यञ्जयति। ते शब्दाः मिलित्वा एकार्थवाचकाः पदपदवाच्याः भवन्ति। अवाचकशब्दाश्च भेरीप्रहरणादिजन्यध्वनिव्यङ्ग्यः। अतः शब्दाभिव्यञ्जकगुणः ध्वन्यात्मकः मानमीयोदेः भाट्टमतानुसारेण युक्तिभिः साधितः। अग्रे एतद् विस्तरेण विविच्यते। प्राकट्यं विषयव्यवस्थापकः सर्वद्रव्यवर्ती सामान्यगुणः। अयं गुणः दार्शनिकानां मध्ये भाट्टैरेव स्वीक्रियते। ज्ञानम् अनुमेयमिति पूर्वमुक्तम्, अथवा ज्ञानम् अर्थापत्तिगम्यम् इत्यपि स्वीक्रियते। तर्हि ज्ञानं कथं ज्ञायते इति जिज्ञासायां ज्ञानानुमापकं लिङ्गं ज्ञातताख्यं ज्ञानोदये सति विषये उत्पद्यते इति स्वीक्रियते। भाष्टैः ज्ञानम् अनुमेयमित्यपि क्वचित् शास्त्रदीपिकादौ प्रतिपादितम्। अत्र तु मानवीयोदये ग्रन्थे ज्ञानम् अर्थापत्तिगम्यमित्येव स्वीकृतं। ज्ञानं ज्ञेयस्य प्रकाशमिति सर्वैरपि स्वीक्रियते। तत्र प्रकाशकं ज्ञानं, प्रकाश्यं विषयः इत्यत्रापि नास्ति प्रतिपत्तिः। कस्यापि प्रकाशकं प्रकाश्येन सह सम्बन्धमन्तरा किमपि न प्रकाशं करोति इत्यपि सर्वैः स्वीक्रियते। प्रकाशकप्रकाशयोः कः सम्बन्धः, अर्थात् ज्ञानज्ञेयोः मध्ये कः सम्बन्धः इति विषये वादिनां विप्रतिपत्तिर्दृश्यते। तत्र बौद्धाः साकारज्ञानवादिनः ज्ञानमेव घटाकारं पटाकारमिति अनुभूयते इति वदन्ति। अद्वैतवेदान्तिनस्तु ज्ञानं निराकारं स्वप्रकाशं तत्र अनाद्यविद्यया विषयः अध्यस्तः। अतः ज्ञानज्ञेयोः सम्बन्धः आध्यात्मिकतादात्म्यसम्बन्धः इति वदन्ति। तार्किका अत्र ज्ञानज्ञेयोः विषयविषयभावसम्बन्धः इति वदन्ति। प्राभाकरास्तु इदमहं जानामि इत्यनुभवात् सर्वेषु ज्ञानेषु ज्ञानं ज्ञाता ज्ञेयमिति त्रयं भासते। एतत्त्रयं ज्ञाता ज्ञानं ज्ञेयं त्रिपुटीपदेन कथ्यते। अत्र ज्ञानं स्वप्रकाशं सत् विषयस्य आत्मनश्च प्रकाशकं भवति। तत्र आत्मनः आश्रयत्वेन प्रकाशो भवति। घटादेश्च विषयत्वेन प्रकाशो भवति। ज्ञानञ्च स्वप्रकाशम् अर्थात् सविषयकज्ञानस्य स्वप्रकाशत्वात् ज्ञानज्ञेयोः विषयविषयभावसम्बन्धः सदा सिद्धः। तदर्थं विषये किमपि फलं न कल्पनीयं। यस्यां संविधि यो अर्थो भासते स तस्या विषयः इति प्राभाकराणाम् आशयः। भाट्टास्तु ज्ञानज्ञेयोः विषयविषयभावसम्बन्धमेव स्वीकुर्वन्ति। परन्तु विषयतायाः नियामकं प्राकट्याख्यं गुणविशेषं द्रव्ये स्वीकुर्वन्ति। घटज्ञानानन्तरं घटः प्रकाशते, घटो भवति, घटप्रकटः इति सर्वैः अनुभूयते। अनेन इदं ज्ञायते घटज्ञाने सति घटः प्रकाशयुक्तो जातः। अत्र घटप्रकाशविशिष्टः इत्यत्र यद्विशेषणं प्रकाशाख्यं तदेव प्राकट्यमिति प्रोच्यते। प्राकट्यं ज्ञातता अवभासः इत्येते पर्यायशब्दाः। यद्यपि अत्र ग्रन्थे प्राकट्यं द्रव्यमात्रवर्ती सामान्यगुणः इत्युक्तं, तथापि गुणकर्मादीनां सर्वेषां पदार्थानां ज्ञानविषयत्वं सङ्गच्छतेव। तदित्थं प्राकट्याश्रयो विषयः इति विषयलक्षणं भाट्टैः स्वीकृतं। प्राकट्यञ्च द्रव्ये ज्ञानेन उत्पद्यते। संयुक्ततादात्म्यसम्बन्धेन चक्षुरादिना प्रत्यक्षं भवति प्राकट्यं।
द्रव्याश्रितमपि प्राकट्यं तेन तादात्म्यसम्बन्धात् जातिगुणकर्माण्यपि परम्परया समाश्रयते। एवं द्रव्यादिप्रतियोगिक अभावेष्वपि स्वाश्रयप्रतियोगिकत्वसम्बन्धेन प्राकट्यं तिष्ठतीति सर्वेषां ज्ञानविषयत्वम् उपपद्यते। तदेवं प्राकट्याख्यो गुणः अवश्यं स्वीकार्यः। अन्यथा ज्ञानानां निराकारत्वात् ज्ञानानां विषयेण सह नियतः विषयविषयभावसम्बन्धो न सिद्ध्येत। तेन च ज्ञानानां प्रतिविषयपक्षपातनियमः घटज्ञानेन घटः विषयीक्रियते, पटज्ञानेन पटो विषयीक्रियते इति न स्यात्। अतः प्राकट्याख्यः कश्चन गुणः भाट्टेरेव स्वीक्रियते। शक्तिः शक्तित्वजातिमान् गुणः शक्तिरित्यभिधीयते। द्रव्यगुणकर्मवृत्तिः श्रुत्या अर्थापत्तिप्रमाणेन च सिद्धा शक्तिः। शक्तिः लौकिकवैदिकभेदेन द्विविधा। तत्र वैदिकशक्तिः विधिगम्या यजेत स्वर्गकामः इत्यादि वाक्यैः यागादीनां स्वर्गादिसाधकत्वशक्तिः ज्ञायते। लौकिकशक्तिस्तु अग्न्यादीनां दाहकत्वशक्तिः अर्थापत्तिगम्या। अग्नौ दाहकत्वं सर्वैरनुभूयते। मणिमन्त्रादिभिः अग्नौ दाहकत्वं नश्यते इत्यपि प्रत्यक्षं। पुनः मणिमन्त्रादीनाम् अभावे अग्नौ दाहकत्वं जन्यते। एवं दाहकत्वस्य अग्नौ कादाचित्कत्व अनुपत्या अग्नौ दाहकत्वशक्तिः अस्ति इति कल्प्यते। इयं च शक्तिः कस्यापि उपादानं नास्ति। शक्तित्वजातियुक्ता कर्मभिन्नेति गुणे अन्तर्भूता इति कल्प्यते। यतः गुणस्य यल्लक्षणम् अत्र स्वीकृतं तल्लक्षणं शक्तौ समन्वितं भवति। अतः इयं शक्तिः गुणे अन्तर्भूता इति भाट्टानाम् आशयः। ननु वायव्यं श्वेतमालभेत भूतिकामः इत्यादि विधेः श्वेतत्वादिगुणविशिष्टस्यैव भूतिसाधनत्वनिश्चयात् गुणेऽपि शक्तिः स्वीक्रियते। गुणे गुणानङ्गीकारात् कथं गुणे अन्तर्भूता भवति इति चेत् उच्यते। अयं नियमः भाट्टे न स्वीक्रियते। परिमाणगुणाधारो द्रव्यम् इति द्रव्यलक्षणं स्वीकृतम्। अतः गुणरूपत्वेपि शक्तेः गुणे वर्तमानता न विरुध्यते। तार्किकास्तु शक्तिः पदार्थेव नास्ति। अग्न्यादीनां स्वभाव एव दाहकत्वम्। अग्नावेव दाहकत्वस्य दर्शनात् जलादावदर्शनाच्च अन्वयव्यतिरेकाभ्यां दाहकत्वम् अग्नेः स्वभावः इति वदन्ति। अत्रोच्यते स्वभावस्य यावद्द्रव्यभावित्वात् मणिमन्त्रादिभिः दाहकत्वस्य नाशो न स्यात्। नाशस्तु भवतीति प्रत्यक्षसिद्धत्वात् स्वभावः दाहकत्वमिति वक्तुं न शक्यते। स्वभावस्यापि नाशो भवति इत्यङ्गीकारे शक्तेरेव नामान्तरं स्वभावमिति स्यात्। ननु मणिमन्त्रादीनां प्रतिबन्धकत्वात् प्रतिबन्धकमणिमन्त्रादिसत्त्वे न दाह प्रतिबन्धकाभावे दाह इति सम्भवे शक्तिकल्पना न कार्या इति चेत् एतन्न युक्तं। यतः अभावः कस्यापि न कारणम्। अतः शक्तिकल्पना आवश्यकी। अकरणे प्रत्यवायजनकं कर्म नित्यकर्म इत्युच्यते भाट्टैः। यथा संध्यावन्दनादिकं नित्यकर्म तत्र प्रत्यवायो नाम पापः। नित्यकर्मणाम् अकरणात् अर्थात् नित्यकर्मकरणाभावात् पापोत्पत्तिः स्वीक्रियते। इति कथं नाभावात् भावोत्पत्तिः इति प्रश्ने प्राप्ते भाट्टैरुच्यते तत्रापि नाभावात् भावोत्पत्तिः अपितु नित्यकर्मकाले नित्यं कर्म विहाय यद् अन्यत् करोति तदेव प्रत्यवायस्य जनकम्। अतः कुत्रापि अभावात् भावोत्पत्तिः न स्वीक्रियते। उक्तं च भट्टाचार्यैः। स्वकाले यद कुर्वंस्तु करोत्यन्यदचेतनः प्रत्यवायोस्य तेनैव नाभावेन स जन्यते। न च विशेषज्ञानाभावः संशयस्य कारणमिति कथम् अभावस्य न कारणता इति वाच्यं। तत्रोच्यते विशेषाभावस्य ज्ञापकत्वमेव न तु कारकत्वम्। अतएव न्यायसूत्रेपि विशेषापेक्षो विमर्शः संशयः इत्युक्तं। तदेवम् अभावस्य कुत्रापि कारणत्वाभावाद् अग्निसंयोगात् सर्वदा दाहो दृश्यते। मणिमन्त्रप्रयोगे तु न दृश्यते। अतः अग्निसंयोगातिरिक्तं यत्किञ्चित् अस्ति दृश्यम् अदृश्यं वेति साधारणप्रमाणेन प्राप्तस्य दृश्यं कारणं किमपि नास्ति इति अनुपलब्ध्य विरोधे तदविरोधाय अदृश्यं कारणं कल्प्यते। तदेव शक्तिपदवाच्यमिति युक्तम्। एवञ्च अर्थापत्तिप्रमाणेन शक्तिः अस्ति इति ज्ञायते। सा शक्तिः गुणे अन्तर्भूता। अतः शक्त्याख्यः एकः गुणः भाट्टैः स्वीक्रियते। उक्तं च मानवीयोदये
यादशादग्निसंयोगात् सर्वदा दाहदर्शनं तादशादेव मन्त्रादिप्रयोगे तददर्शनात् अग्निसंयोगातिरिक्तं यत्किञ्चित् कारणान्तरम् अस्ति दर्शमदर्शं वेत्येवं साधारणी प्रमा दृश्यादर्शनजाभावप्रमाणेन विहन्यते तत्रानयोर्विरोधे सत्यविरोधाय कल्प्यते अदृश्यं कारणं किञ्चित् सा शक्तिरिति गीयते गुणोऽस्य लक्ष्मसद्भावाद् अस्याश्च गुणता मता प्राभाकरास्तु शक्तेः गुणे अन्तर्भावो न युक्तः पदार्थान्तरमेव युक्तमिति शक्तेः अनुमानगम्यत्वं च स्वीकुर्वन्ति। अत्र ग्रन्थकारैः प्रत्यक्षतो दृष्टसम्बन्धस्यैव लिङ्गस्य अनुमापकत्वात् शक्तिसद्भावे तादृशलिङ्गाभावात् शक्तेः अर्थापत्तिगम्यत्वं युक्तं पदार्थान्तरत्वं तु कौमारिलानामपि इष्टमेवेति प्रतिपादितं। केचन यागजन्यस्य अपूर्वस्यापि गुणान्तरत्वं पदार्थान्तरत्वं वा इति वदन्ति। अत्र ग्रन्थे अपूर्वस्य शक्तावेव अन्तर्भावः स्वीकृतः। उक्तञ्च तस्मात् फले प्रवृत्तस्य यागादेः शक्तिमात्रकम् उत्पत्तौ वापि पश्वादेरपूर्वं न ततः पृथक् तदेवं मानमीयोदय ग्रन्थदिशा 24 गुणाः सन्ति इति तार्किकप्राभाकरादिमतानां विवेचनपूर्वकं प्रतिपादितम्। इदानीं भाट्टमतस्य गुणविवेचने किं वैशिष्ट्यमिति निरूप्यते। मीमांसादर्शने भाट्टप्रस्थाने एव स्वीकृता गुणाः त्रयः सन्ति। ते च ध्वनिः प्राकट्यं शक्तिश्चेति। एतेषां गुणानां मध्ये प्राकट्याख्यो गुणो न क्वापि दर्शनान्तरे स्वीक्रियते यतः ज्ञानं प्रत्यक्षं न भवति इति भाट्टेरेव स्वीक्रियते। ज्ञानस्य प्रत्यक्षाभावात् तदुपपादकं प्राकट्यं विषयनिष्ठं फलमिति ज्ञानताप्रकाशाद्यपरपर्यायं गुणविशेषो भाट्टैः स्वीक्रियते। साकारं ज्ञानं ज्ञानमेव तद्दद्विषयाकारेण भासते इति बौद्धानां मतस्य निराकरणार्थं वैदिकमतस्य साध्यसाधनविषयात्मकवैदिककर्मकलापस्य प्रामाण्यस्य स्थापने प्रवृत्ताः भाट्टाः ज्ञानमेव अप्रत्यक्षमिति साधनार्थं ज्ञानजन्यं प्राकट्याख्यं गुणं समर्थयन्ति। शक्तिगुणश्च भाट्टेरेव स्वीक्रियते। प्राभाकरे शक्तेः पदार्थान्तरत्वं प्रतिपाद्यते। भाट्टाः पदार्थान्तरस्य कल्पनापेक्षया क्लिप्तेषु पदार्थेष्वेव शक्तेरन्तर्भावकल्पने लाघमिति शक्तेः गुणत्वं स्वीकुर्वन्ति इति मानमीयोदयग्रन्थकाराणां मतं। तार्किकास्तु शक्तेरन्तर्भावम् अभावे वदन्ति। भाट्टास्तु अभावस्य कारणत्वेन नोपपद्यते इति शक्तेः प्रतिबन्धकाभावे अन्तर्भावो न युक्तः अतः शक्तिः भावरूपा इति स्वीकुर्वन्ति। ध्वनिरपि गुणः इति भाट्टैः स्वीक्रियते। भाट्टमते शब्दस्य विभुद्रव्यत्वात् शब्दे क्रमस्य असम्भवात् शब्दानां पदवाक्यादिरूपेण अभिव्यक्तिः ध्वनिमूलेति तदर्थं ध्वनिगुणस्य स्वीकारः युज्यते। तार्किकास्तु शब्दो द्विविधः ध्वन्यात्मको वर्णात्मकश्चेति। द्विविधोऽपि शब्दः अनित्यः आकाशस्यैव विशेषगुणः। तत्र ध्वन्यात्मकशब्दं प्रति गगनं समवायिकारणं भेर्याकाशसंयोगो असमवायिकारणं भेरीदण्डसंयोगादिः निमित्तकारणं। विभागजन्यध्वन्यात्मक आद्यशब्दं प्रति वंशदलाकाशविभागो असमवायिकारणं आकाशसमवायिकारणं वंशदलद्वयविभागो निमित्तकारणं। वर्णात्मक आद्यशब्दं प्रति कंठताल्वादिना आकाशसंयोगो असमवायिकारणं आकाशः समवायिकारणं कंठताल्वादिना वायुवादिसंयोगो निमित्तकारणं। द्वितीयादिशब्दं प्रति आद्यशब्दो असमवायिकारणं। न च भेर्याकाशसंयोगस्य ध्वन्यात्मकशब्दं प्रति कंठताल्वादिना आकाशसंयोगस्य वर्णात्मकशब्दं प्रति कारणत्वे मानाभाव इति वाच्यं। तार्किकमते भावकार्यस्य असमवायिकारणजन्यत्वनियमात् भेर्याकाशसंयोगस्य ध्वन्यात्मकशब्दं प्रति घण्टाद्याकाशसंयोगस्य वर्णात्मकशब्दं प्रति असमवायिकारणत्वं स्वीक्रियते। गकारः उत्पन्नः गकारो नष्टः इति प्रतीत्या एव मृदङ्गा शब्दोत्पन्न इति प्रतीत्या च शब्दस्य अनित्यत्वमेव। अतः ध्वनिरपि शब्द एव न तु पृथग्गुणः। आकाशस्य गुणः शब्दात्मक इति वदन्ति। भाट्टानाम् एवं समाधिः अत्र उच्यते। गुणस्य सर्वत्र घटे रूपं जले रसः इति साश्रयतया प्रतीयमानत्वात् शब्दस्य च अनेन गकारः उच्चरितः मया च गकारश्रुतः इति निराश्रयत एव प्रतीतिदर्शनात् शब्दो द्रव्यमिति अभ्युपगम्यते। तस्य च परिच्छिन्नत्वे सर्वत्रोपलब्ध्यभावप्रसङ्गात् विभुः अर्थात् सर्वगता इति च अङ्गीक्रियते। औत्पत्तिकसूत्रे
शब्दार्थयोः सम्बन्धस्य स्वाभाविकत्वं नित्यत्वञ्च औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः इति स्वीकृते। तच्च शब्दनित्यतया अर्थनित्यतया च सिद्ध्यति। अतः शब्दस्य अर्थस्य शब्दार्थयोः सम्बन्धस्य च नित्यत्वेन वेदप्रामाण्यम् अभ्युगम्य वैदिककर्मणाम् अभ्युदयकारित्वम् अत्र मीमांसादर्शने वर्ण्यते। शब्दस्य विभुत्वादेव नित्यत्वं सिद्ध्यति। स च शब्दः द्वेधा उपलभ्यते। भेदीप्रहरणादिजन्यध्वनिनाभिव्यक्तः सन् क्वचिदुपलभ्यते, तालवादिव्यापारजन्यध्वनिना अभिव्यक्तः सन् क्वचिदुपलभ्यते। तत्र भेदीप्रहरणादिजन्यध्वनिव्यङ्ग्यः शब्दः अवाचकः कस्यापि अर्थस्य स्पष्टरूपेण वाचको न भवति। ताल्वादिव्यापारजन्यध्वनिव्यङ्ग्यः शब्दः वर्णात्मकः वाचको भवति। ताल्वादिव्यापारेण भेदीदण्डसंयोगेन वा शब्दो न जन्यते, उभयत्रापि ध्वनिरेव जन्यते। ध्वनिश्च वायुगुणः न तु शब्दः। उत्पन्नश्च ध्वनिः शब्दम् अभिव्यञ्जयति। अतएव गान्धर्वशास्त्रविदः मृदङ्गादिवाद्यवादनेन गानमिदं स्पष्टम् अभिव्यक्तं, गानमिदं तथा स्पष्टरूपेण नाभिव्यक्तम् इति व्यवहरन्ति। अनेन इदं स्पष्टम् अवगम्यते। ध्वनिः अन्यः, शब्दश्च अन्यः। शब्दश्च नित्यः, ध्वनिश्च अनित्यः। सोऽयं गकार इति प्रत्यभिज्ञया शब्दस्य नित्यत्वम् अवगम्यते। गकारः उत्पन्नः इति तु प्रतीतिः ध्वनिविषयिका। वाचकश्च वर्णात्मकः शब्दः पदरूपेण अर्थं बोधयति। एकार्थवाचिनां वर्णानां समाहार एव पदमुच्यते। उक्तञ्च मानवीयोदये वर्णात्मकानां शब्दानां सम्भूयैकार्थवाचिनां समाहारं पदं प्राहुराचार्यमतकोविदाः। पदञ्च क्रमाधीनमिति विषकलितवर्णानाम् अवाचकत्वात् वक्तव्यं भवति। वर्णानां नित्यानां सर्वगतानां स्वतः क्रमो न भवति। अतस्तदर्थं ध्वनीनाम् आवश्यकता। ध्वनयो हि क्रमवर्तिनः क्रमेण शब्दान् अभिव्यञ्जयन्तः स्वीयं क्रमं वर्णेष्वपि दर्शयन्ति। न च सजातीयानामेव व्यञ्जकत्वं दृष्टं यथा पार्थिवं घ्राणेन्द्रियं गन्धेन गन्धान् अभिव्यनक्ति, आप्यं रसनेन्द्रियं रसेन रसान् व्यञ्जयति। शब्दः द्रव्यं, ध्वनिश्च वायुगुणः। वायवीयः सा कथं शब्दान् व्यञ्जयति इति वाच्यं। विजातीयानामपि अभिव्यञ्जकत्वं लोके दृश्यते। यथा तेजसः प्रदीपादिः घटाद्यभिव्यञ्जकः, अर्थात् चाक्षुषस्य तेजसः आप्यायनं कुर्वन् प्रदीपः यथा चाक्षुषाणां घटादीनां व्यञ्जको भवति, तथा ध्वनयोपि श्रोत्रसंस्कारं कुर्वन्तः शब्दाभिव्यञ्जकाः भवन्ति। ननु ध्वनिरेव वर्णो भवतो ध्वन्यतिरिक्तः शब्द एव मास्तु इति वाच्यं। वर्णेषु नित्येषु सस्वेव तानादाय ताल्वादिव्यापारेण जन्यैः ध्वनिभिः क्रमविशेषः निष्पादयितुं शक्यते। यथा परमाणुभिः घटादीनाम् उत्पादनं क्रियते, वर्णाभावे तु किं मूलो व्यापारः स्यात्, न हि निरुपादानं कार्यं किमपि भवति। अतः ताल्वादिसंयोगविभागक्रमविषयेण तत्प्रेरितानां ध्वनीनामपि क्रमो भवति। ताल्वादयो ध्वनयश्च जात्या नित्याः। तेन च गकारौकारविसर्जनीयानां गहः इत्यत्र क्रममिच्छन् तदभिव्यञ्जकानां ध्वनिजातीयानां तदनुरूपेण क्रमेण प्रेरणं चिकीर्षन् ताल्वादिसजातीयानां स्थानानां संयोगविभागो क्रमेण आरभेते इति तद्वशेन विभूनामपि वर्णानां क्रमज्ञानेन गः इति पदस्य बोधो भवति। तदेवं नित्यस्य वर्णस्य अर्थात् कूटस्थनित्यस्य नेतक्रमविशेषेण पदविशेषणरूपेण भानार्थं ध्वनीनां स्वीकारः अपेक्षते। अतः शब्दः वाचकावाचकभेदेन द्विविधः। तदभिव्यञ्जकाः ध्वनयः वायवीयाः प्रयत्नजन्याः अनित्या गुणविशेषा इति युक्तं। तदेवं भाट्टमते तार्किकाणां शब्दः धर्मः अधर्मः इति गुणत्रयस्य स्थाने ध्वनिः प्राकट्यं शक्तिः इति गुणत्रयस्य निमेषेण 24 गुणाः सन्ति इति प्रतिपाद्यते इति सिद्धम्। इदानीं विषयसङ्ग्रहः उच्यते। अत्र गुणविवेचनम् इत्यस्मिन् पाठे आदौ अस्माभिः गुणस्य लक्षणं किमिति निरूपितं। तद्गुणस्य लक्षणं कर्मणो भिन्नत्वे सति उपादानत्वरहितत्वे सति अवान्तरजातिमत्वं। सर्वेषु रूपादिगुणेषु रूपत्वादि जातिः अस्ति। एवं गुणेषु उपादानत्वं नास्ति, द्रव्यमेव उपादानकारणं भवति। कर्मभिन्नत्वम् अस्त्येव, अतः एतल्लक्षणम् अत्र सङ्गच्छते। तदनन्तरं
कति गुणाः सन्ति इति प्रतिपादितं। तत्र 24 गुणाः इति वैशेषिकदर्शने स्वीकृतम्, अत्रापि भाट्टमते अपि 24 गुणाः स्वीक्रियन्ते। तत्र रूपरसादि गुणानाम् उभयत्र सामान्यं, परन्तु ध्वनिः, शक्तिः, प्राकट्यम् इति गुणत्रयं भाट्टमते एव स्वीक्रियते इति विशेषः। न्यायदर्शने तु शब्दः, धर्मः, अधर्मः एतत्त्रयं गुणत्वेन स्वीक्रियते। अतः शब्दः द्रव्यमेव इति द्रव्यनिरूपणे प्रतिपादितम्, अत्रापि विवेचितं। शब्दस्य द्रव्यत्वादेव शब्दाभिव्यञ्जकत्वेन ध्वनिः इति गुणः स्वीकार्यो भवति। तदनन्तरं धर्माधर्मयोः क्रियारूपत्वं भाट्टे स्वीक्रियते। यतः देवतोद्देशेन द्रव्यत्यागो यागः, याग एव धर्मः। यतः यागादीनामेव धर्मत्वं चोदनालक्षणो अर्थो धर्म इति सूत्रे एव प्रतिपादितम्। अन्यत्रापि स्पष्टमेव उक्तं यज्ञकर्म प्रधानं तद्धि चोदनाभूतम् इति सूत्रमुखेनैव यागादीनां कर्मत्वं, कर्मण एव धर्मत्वं ज्ञायते। तार्किकाः कर्मजन्यम् अपूर्वं धर्मः इति वदन्ति। अतः तन्मते धर्माधर्मयोः गुणत्वम्, अत्र तु धर्माधर्मयोः कर्मत्वमेव। अतः एतद् गुणद्वयस्य स्थाने भाट्टमते प्राकट्यम् एकः गुणः, शक्तिः एकः गुणः इति स्वीक्रियते। शक्तिः तार्किके न स्वीक्रियते एव, परन्तु अत्र शक्तिः कश्चन गुणविशेषः स्वीक्रियते। यथा अग्न्यादीनां स्वभाव एव शक्तिश्चेतो तदानीं अग्न्यादौ दाहकत्वं कादाचित्कं न स्यात्। सर्वदा अग्न्यादौ दाहकत्वं स्यात्, परन्तु एवं न दृश्यते। क्वचित् अग्न्यादौ दाहकत्वं, क्वचित् मणिमन्त्रादिसन्निधाने अदाहकत्वम् इति दृश्यते। अतः भाट्टैः शक्त्याख्यः कश्चन गुणविशेषः स्वीक्रियते। तदनन्तरं प्राकट्यं, प्राकट्याख्यगुणः भाट्टानामेव अपेक्षितः। यतः भाट्टाः वेदस्य प्रामाण्यस्थापनपूर्वकं वेदोक्तकर्मणामेव धर्मत्वं यागादीनां प्रतिपादनार्थं प्रवृत्ताः। एतेषां प्रतिद्वन्द्विभूताः बौद्धाः। तत्र बौद्धमते ज्ञानं साकारम्, अर्थात् ज्ञानमेव भासते इति योगाचार्यैः स्वीक्रियते। तन्मतखण्डनाय आचार्य उच्यते ज्ञानं न प्रकाश्यते, अर्थात् ज्ञानमेव प्रत्यक्षं नास्ति। ज्ञानं प्रत्यक्षं नास्ति तर्हि ज्ञानं प्रत्यक्षं नास्ति चेत् घटं जानामि पटं जानामि इति व्यवहारः कथं स्यात्? मया घटो ज्ञातः, अर्थात् घटज्ञानं मयि अस्ति इति व्यवहारः कथं स्यात्? एतद्विवेचनार्थं कश्चन ज्ञातताख्यः पदार्थः स्वीक्रियते। सा च ज्ञातता गुणे अन्तर्भूता इति स्वीक्रियते। एवञ्च भाट्टमते 24 गुणाः सन्ति। तन्मध्ये ध्वनिः, शक्तिः, प्राकट्यम् इति गुणत्रयस्य वैशिष्ट्यम् इत्युक्त्वा गुणपदार्थविवेचनम् इति पाठः समाप्तिं गतः। सर्वेषां भवतां धन्यवादः। नमो नमः।